इति दुःखत्रयस्य आत्यन्तिकी निवृत्तिः कथं वा भवति इति जिज्ञासायां सांख्यशास्त्रे उक्तं व्यक्ताव्यक्तज्ञविज्ञानात् इति। सांख्यशास्त्रे तावत् 25 तत्त्वानां निरूपणं कपिलमहर्षिणा कृतं। तत्र तेषां ज्ञानेनैव आत्यन्तिकदुःखनिवृत्तिर्भवति इत्युक्तम्। तदाह भागवतेऽपि अथ ते सम्प्रवक्ष्यामि सांख्यं पूर्वैर्विनिश्चितम् यद्विज्ञाय पुमान् सद्यः विज्ञाय पुमान् सद्यः वैकल्पिकं भ्रमः। यद्विज्ञाय पुमान् सद्यः जह्यात् वैकल्पिकं भ्रमम् इति। पूर्वं पूर्वाचार्यैः इत्युक्ते तत्र न इत्युक्ते तद् उद्धवाय तत् वचनम् एवं मैत्रिमुनि उद्धवाय वचनं कृष्ण। तस्मात् सांख्यसिद्धान्ते व्यक्ताव्यक्तज्ञविज्ञानादेव विवेकख्यातिः, तस्मात् मोक्षः तत्त्वज्ञानं। तत्र इदानीं मया सांख्यशास्त्रे सूक्ष्म शरीरस्य विचारे यथामति अत्र प्रस्तुयते। सांख्यसिद्धान्ते प्रत्यक्ष परिदृश्यमान प्रत्येक प्राणिनः स्थूलशरीरातिरिक्तं सूक्ष्मशरीरं भवति इति स्वीक्रियते। सूक्ष्मशरीरस्य लिङ्गशरीरम् इत्यपि नामान्तरं वर्तते। तत्र सूक्ष्मशरीरस्य महत्त्वं, अहङ्कारत्वं, मनसः, पञ्चतन्मात्राणां, पञ्चकर्मेन्द्रियाणां, पञ्चज्ञानेन्द्रियाणां च संयोगः भवति। एवं 18 तत्त्वेभ्यः सूक्ष्मशरीरं भवति इत्युच्यते। तत् सूक्ष्मशरीरं नियतं भवति इत्युक्तं सांख्यकारिकायां सूक्ष्माः तेषां नियताः इति। तेषाम् इत्यनेन विशेषाणां पञ्चमहाभूतानां सूक्ष्मशरीराणां स्थूलशरीराणां मध्ये सूक्ष्मशरीरं नियतं भवति इति। नियतमित्यनेन सर्गादारभ्य सृष्टितः महाप्रलयपर्यन्तं तत् तिष्ठति इत्यर्थः। स्थूलं तु अनियतम्। अनियतम्। एकैकस्मिन् जन्मनि एकैकं भवति। 18 तत्त्वानि कानि उक्तानि? सूक्ष्मशरीरं, महत्तत्त्वम्, अहङ्कारतत्त्वम्, 11 इन्द्रियाणि, पुनः पञ्चतन्मात्राणि। इदं सूक्ष्मशरीरं पूर्वं स्थूलशरीरं परित्यज्य पुनः उत्तरोत्तरं स्थूलशरीरं प्राप्नोति। एतादृशस्य सूक्ष्मशरीरस्य स्वरूपम् उच्यते कारिकायां पूर्वोत्पन्नमसक्तं नियतं महदादिसूक्ष्मपर्यन्तं संसरति निरुपभोगं भावैरधिवासितं लिङ्गम् इति। अत्र पूर्वोत्पन्नम् इत्यनेन उच्यते सृष्टिकाले प्रथमक्षणे एव प्रकृतिः एव सृष्ट्याः प्रथमक्षणे एव प्रकृतिः सूक्ष्मशरीरम् उत्पादयति इति। सूक्ष्मशरीरम् एकमेव चेदपि कर्मभेदात् व्यक्तिभेदः जायते। यदा महाप्रलयः भवति ततः परं यदा पुनः सृष्टिकार्यम् आरभ्यते तदा एव सूक्ष्मशरीराणामपि
सूक्ष्मशरीराणाम् उत्पत्तिः भवति इति इत्युक्ते प्रलयकाले नश्यति सूक्ष्मशरीरं पुनः उत्पद्यते सृष्टिकाले। प्रलयकाले नश्यति नाम लयः भवति तस्य, तस्मादेव लिङ्गम् इत्युच्यते, तस्य लीयते इत्येव लिङ्गम्। अन्यथा तस्य शरीरस्य नित्यत्वं यदि नियतम् इत्यपि उच्यते तर्हि तस्य पुरुषसाधारण्यं स्यात्, परन्तु महाप्रलये तस्य लयः भवति इति कृत्वा लिङ्गम् इति तस्य द्योतकं भवति, नाम विनाशस्य द्योतकं, यतोहि तस्य जन्म अपि भवति। न इदानीं प्रलयकाले तर्हि कर्मणां का गतिः? सूक्ष्मशरीरं नष्टं चेत् कुत्र तिष्ठति कर्म? प्रलयकाले सर्वं प्रकृतौ इदानीं तस्य सुतरां नाशः इति नोच्यते खलु। यथा सुषुप्तिकाले मनः विलीनं भवति, इन्द्रियाणि विलीनानि भवन्ति, पुनः जाग्रद्दशायाम् आविर्भवति, तिरोभावः आविर्भावः। तथैव अत्रापि अस्य सूक्ष्मशरीरस्य तिरोभावः न तु सुतरां नाशः। यदा पुनः आविर्भवति तर्हि तद्गतस्य कर्मराशेः पुनः फलोन्मुखत्वं भवति। महाप्रलये इयं चर्चा, अवान्तरप्रलये यदि इत्थं स्यात् आविर्भावः तिरोभावः तर्हि कर्माणि कुत्र इति प्रश्नः भवितुमर्हति। अग्रे सृष्टिः अस्ति चेत् तदानीं महाप्रलयात् परमपि सृष्टिः अनुमन्यते कश्चित्। तत्र भेदः प्रलयोत्तरं सृष्टिः भवति खलु, तदानीं कथम् इति प्रश्नः। तदेव प्रलयविषये महान् चर्चा अस्ति, महाप्रलयः अस्ति वा नास्ति वा। प्रलयोत्तरं यस्मात् प्रलयादुत्तरं सृष्टिः भवति तस्मिन् प्रलये विलयः भवति चेत् कथमग्रे सृष्टिः इति प्रश्नः। तस्य इदमुत्तरम्। प्रकृतौ एव तस्य तिरोभावः। एवं तत्रैव। तर्हि अग्रे उक्तं पूर्वोत्पन्नम् असक्तम् इति। असक्तम् इत्यनेन तस्य सूक्ष्मशरीरस्य गतिः न कुत्रापि बाध्यते, तस्मात् तद् असक्तं भवति। इत्युक्ते तत् आकाशेऽपि गन्तुं शक्नोति, लोकत्रयेषु तस्य सञ्चारः भवति। कदा? सूक्ष्मशरीरस्य यदा कदापि न, यदा तस्य स्थूलशरीरं न भवति तदा। स्थूलशरीरात् विनिर्मुक्तं सत्। परन्तु योगिनां तु स्थूलशरीरे सत्यपि स एव योगः। तस्मात् असक्तम् इत्यपि तस्य लक्षणम् उक्तं, नाम स्वरूपम् उक्तम्। अग्रे उच्यते नियतमिति। नियतमित्यनेन तु सर्गादितः तत् प्रलयपर्यन्तं तिष्ठति इत्येव तस्य नियतत्वम् उच्यते। परन्तु लिङ्गम् इत्यपि उक्तम् इत्यतः तत् पुरुषवत् नित्यं न, अपि तु पारमार्थतः तद् नित्यं न भवति चेदपि तस्य नियतत्वादेव नित्यमित्युच्यते। स्थूलशरीरापेक्षया नित्यत्वं दर्शयति एवं। पुनः तत्त्वज्ञानोत्तरं तत्तु नश्यति। एवं वदामि, यदा तु विवेकख्यातिः भवति, विवेकख्यातिः, ततः परं पुनः स्थूलशरीर नाम यदा विवेकख्यातिः भवति तदा सूक्ष्मशरीरं नश्यति इति तु वक्तुं न शक्यते। परन्तु सूक्ष्मशरीरे पुनः स्थूलशरीर उत्पत्ति अर्हता न भवति। यथा भ्राष्टभर्जित बीजं भवति, तत् पुनः सस्यं यथा नोत्पादयति, तद्वत् विवेकख्यात्यानन्तरं सूक्ष्मशरीरं भवति चेदपि तत्र पुनः उत्पत्तिशक्तिः नाम पुनः स्थूलशरीर उत्पत्तिशक्तिः उत्पादनशक्तिः नश्यति। तत्त्वज्ञानम् व्यक्तव्यक्तयोः प्रकृतिपुरुष विवेक पृथक् स्थूलशरीरं पुनः नोत्पद्यते, सूक्ष्मशरीरं यदा तु इत्युक्ते दुःखं नोत्पद्यते, स्थूलशरीरं नोत्पद्यते चेत् दुःखं नोत्पद्यते, प्रयोजनं प्राप्तं, कर्मभोगाय प्राप्तं, किन्तु सूक्ष्मशरीरं तथैव अस्ति खलु। यदि अज्ञानशरीरं नाम कारणशरीरमेव
लीनं गतं तर्हि पुनः सूक्ष्मशरीरस्थूलशरीरयोः कथम् अवस्थानमेव कथं भवति? स्थूलशरीरस्य नास्ति, अज्ञानम् इदानीं यदि तत्त्वज्ञानेन नष्टमस्ति तर्हि पुनः सूक्ष्मशरीरस्य कथम् अवस्था? सूक्ष्मशरीरम् इत्युक्ते तत्र कर्मवासना इत्यादिकं भवति। यदा कर्मवासना नष्टा तदा खलु विवेकख्यातिः भवति। विवेकख्यात्यानन्तरं तद् नष्टं चेत् पुनः जन्म न भवति, पुनः स्थूलशरीरप्राप्तिः न भवति। इदानीं वासनापि नास्ति खलु, तर्हि सूक्ष्मशरीरस्य तत्र अपेक्षा नास्ति, अतः तदपि नष्टं भवति इति उक्तम्। न, तस्याः प्रश्नः सूक्ष्मशरीरं तु अस्ति खलु इति, एवं खलु? यद्यपि इदानीं संसारः नास्ति, दुःखं नास्ति, तथापि सूक्ष्मशरीरं स्थित्वा किं करिष्यति इति कुतः? परन्तु इदानीं तस्य सूक्ष्मशरीरमपि तत् यथा तत्र वेदान्ते किं समाधानम् उच्यते वदतु? आत्मसाक्षात्कारोत्तरं श्रुतिरेव अस्ति खलु? सूक्ष्मशरीरस्य का प्रकृतिः, कारणं किम्? तत्तत्त्वे विलीनं भवति इति। तत्तत्त्वे विलीनं भवति। तदेव कर्मवासना नष्टादीन 18 तत्त्वानि उक्तानि, तानि तथैव सन्ति। तत्तु प्रकृतौ विलयं यान्ति इति वक्तुं शक्यते। यथा प्रलयकाले विलयं यान्ति तथैव अत्रापि। सूक्ष्मशरीरं विषयभोगाय स्थूलशरीरम् आश्रयते। स्थूलशरीरं विना सूक्ष्मशरीरस्य विषयोपभोगः न सम्भवति। अतः उक्तं निरुपभोगम् इति। यदा यावत्पर्यन्तं पूर्णतः विषयोपभोगः न सम्भवति तावत्पर्यन्तं पुनः पुनः स्थूलशरीरप्राप्तिः नानायोनिषु जन्मप्राप्तिः भवत्येव। ततः परम् उच्यते भावैरधिवासितम् इति। अत्र कारिकायां भावशब्दैः बुद्धेः धर्माः उच्यन्ते। यथा राग ज्ञान अज्ञानादयः, ते च धर्माः बुद्धौ भवन्ति। सूक्ष्मशरीरे बुद्धिः भवति इति कृत्वा यथा सुगन्धितचम्पकापुष्पैः युक्तं वस्त्रमपि सुगन्धितं भवति, तद्वत् भावैः युक्ता बुद्धिरपि इदानीं सूक्ष्मशरीरे वर्तते इति कृत्वा सूक्ष्मशरीरम् इदानीं बुद्धिवशात् इतस्ततः सञ्चरति इति वक्तव्यम्। अत्र इदानीं शङ्का भवति, यदि भावैः युक्ता बुद्धिः उपरक्तं भवति इति खलु उक्तम्। इदानीं भावैः अधिवासः, भावः इत्युक्ते ज्ञानम् अज्ञानम् इति इत्यादयः। तर्हि कुत्र वस्तुतः कुत्र सन्ति? बुद्धौ एव। वस्तुतः बुद्धौ एव सन्ति। सूक्ष्मशरीरे तु न सन्ति, बुद्धौ एव सन्ति। तथापि भावैः अधिवासितम् इत्युक्तम्। इदानीं सूक्ष्मशरीरं भावैः अधिवासितं भवति इति। परन्तु भावैः इत्युक्ते साक्षात् सूक्ष्मशरीरे भावाः न सन्ति इति कृत्वा कथं तत्र उपरतिः इति चेत् तदा उक्तं यथा पुष्पयुक्तं वस्त्रमपि सुगन्धितं भवति, तद्वत् भावैः युक्ता बुद्धिः अत्र अस्ति इति कृत्वा सूक्ष्मशरीरमपि इदानीम् उपरमणं करोति तत्र इति। तर्हि रागः नाम इच्छादयः बुद्धिरेव धर्माः साङ्ख्यमतानुसारम्। आम्, मनोधर्मास्तर्हि मनोधर्माः सङ्कल्पविकल्प तत्सर्वं वेदान्तानुसारम्। अत्र इतोपि विस्तारः अस्ति खलु प्रपञ्चः, अस्ति वा न? महान् प्रपञ्चः अस्ति, बुद्धेरेव अङ्गीक्रियते। वेदान्तानुसारं बुद्धिः, मनः, अहङ्कारः, चित्तमिति अन्तःकरणस्य चत्वारः प्रभेदाः। अत्र तु तथा न, अत्र किञ्चित् वैलक्षण्यम् अस्ति। मनः कुत्र आगच्छति, बुद्धिः कुत्र अस्ति, बुद्धिः किं स्थानं? द्वितीयं अहङ्कारः ततः मनः अनन्तरं तु कार्यकारणभावः अस्ति, प्रकृतिविकृतिभावः अत्र अस्ति। वेदान्ते तु तथा नास्ति।
तर्हि एवं शङ्का स्यात्, यदि बुद्धिः एव सूक्ष्मशरीरस्य इतस्ततः भ्रमणे कारणं चेत् सूक्ष्मशरीरस्य का अपेक्षा? सूक्ष्मशरीरं मास्तु, बुद्धिरेव भवतु इति। कुत्र भवतु? बुद्धिरेव भवतु इत्युक्ते कारणं, यदि बुद्धिरेव कारणमिति इदानीम् अत्र स्वीक्रियते अस्ति अत्रैव तर्हि इत्युक्ते कर्म स्थूलशरीरे सूक्ष्मशरीरम् अस्ति खलु, हा, हा, हा। सूक्ष्मशरीरेण साकं बुद्धिरपि अस्ति खलु, हा। सूक्ष्मशरीरं विहाय बुद्धिः शरीरे भवतु। सूक्ष्मशरीरं मास्तु, बुद्धिरेव तत्र नियामकं भवतु कर्म भोगाय। यथा सूक्ष्मशरीरं कारणं भवति तद्वत् तथा बुद्धिरेव कारणं भवतु इति। तथा यदि बुद्धेः कारणत्वस्वीकार्य तत्र स्वीकारः न क्रियते, सूक्ष्मशरीरस्य अपेक्षा अस्ति इत्यत्र कारिका उच्यते। चित्रं यथाश्रयमृते स्थाणवादिभ्यो विना छाया, तद्वत् विना विशेषैः न तिष्ठति निराश्रयं लिंगम् इति। अत्र यथा चित्रं पटं विना न तिष्ठति, तद्वत् बुद्ध्यादयः सूक्ष्मशरीरं विना न तिष्ठन्ति इति। बुद्ध्यादयः इत्यनेन 13 तत्त्वानां ग्रहणं भवति। बुद्धिः, अहङ्कारः, 11 इन्द्रियाणि इति। एतेषाम् आश्रयः सूक्ष्मशरीरमेव भवति। यतोहि यदा जन्मात् मरणपर्यन्तं वयं स्थूलशरीरमिति स्वीकुर्मः, तत्र इदानीं सूक्ष्मशरीरं नास्ति चेदपि बुद्ध्यादीनां 13 तत्त्वानां स्थूलशरीरे आश्रयः इति, स्थूलशरीरे एव तेषां भावः इति वक्तुं शक्यते। स्थूलशरीरमेव तेषाम् आश्रयः भवति इति वक्तुं शक्यते। यदा तु स्थूलशरीरं नास्ति, नाम इतोपि जन्म नास्ति, तदा तेषां 13 तत्त्वानाम् आश्रयः कः भवितुमर्हति इति शङ्का तु तत्र भवति। तस्मात् सूक्ष्मशरीरस्य सूक्ष्मशरीरं स्वीकर्तव्यमेव। सूक्ष्मशरीरस्य स्वीकारे सति स्थूलशरीराभावेपि सूक्ष्मशरीरं भवति इति कृत्वा बुद्ध्यादीनां 13 तत्त्वानां सूक्ष्मशरीरे आश्रयः भवति। सूक्ष्मशरीरम् आश्रित्य तानि तत्त्वानि तिष्ठन्ति इति। तत्र इदानीम् आगमप्रमाणमपि दृश्यते। यथा अंगुष्ठमात्रं पुरुषं निश्चकर्ष यमो बलात् इति प्रमाणम्, आगमप्रमाणम्। ते अत्र अंगुष्ठमात्रं पुरुषः इत्यत्र अंगुष्ठमात्रम् इति सूक्ष्मशरीरस्यैव उपलक्षणं भवति। महाभारतस्य उपलक्षणं तत्तु वदतु किमस्ति, श्लोके किमस्ति? पञ्चकर्ष अंगुष्ठमात्रं पुरुषं निश्चकर्ष यमो बलात्। यमो बलात्, यमस्य आख्यानं कुत्र अस्ति? महाभारते इति श्रुतं, तत्र ब्रह्मसूत्रे कुत्र आगतम्? गरुडपुराणेपि अस्ति एवं। बहुत्र भवतु। इदानीम् आगमः इति कथम् उक्तम् इति वा? श्रुति इति ज्ञातं मया, आगमित्यनेन। आगमः, आगमशब्दस्य बहुधा प्रयोगः क्रियते। प्रामाणिकः कश्चन शब्दः इति, कदाचित् स्मृतिर्वा भवेत्, कदाचित् महाभारतं वा अन्यद्वा। अस्यामेव कारिकायां पुनः लौकिकदृष्टान्तमपि यथा उक्तं, स्थाणवादिभ्यो विना यथा छाया इति। नाम वृक्षः नास्ति चेत् छाया यथा न भवति तद्वत् इति। एवमेव सूक्ष्मशरीरं विना बुद्ध्यादयः न तिष्ठन्ति इति। तस्मात् सूक्ष्मशरीरस्य अपेक्षा अस्ति। पुनः सूक्ष्मशरीरस्य प्रयोजनं किम् इति तु शङ्का उदेति। तदा उक्तं पुरुषस्य भोगापवर्गसाधनमेव भवति सूक्ष्मशरीरमिति। भोगः पुनः अपवर्गसाधनमिति।
लिङ्गशरीरं यावत्पर्यन्तं भवति तावत्पर्यन्तं लिङ्गशरीरमेव पुरुषस्य संसारे नाम पुरुषं पुनः पुनः संसारयति। अतः भोगसाधनं लिङ्गशरीरमेव भवति, पुनः अपवर्गसाधनमपि लिङ्गशरीरमेव भवति। यथा सर्वव्यापकप्रकृतेः भोगः अनेनैव सूक्ष्मशरीरेण सिद्ध्यति। तस्मात् सूक्ष्मशरीरं भोगायतनम् इत्युच्यते। सूक्ष्मशरीरं भोगायतनं स्थूलशरीरम् उक्तं खलु सूक्ष्मशरीरं विना न भवति इति। तावता स्थूलशरीरं नापेक्षितमिति न, स्थूलशरीरम् अपेक्षितमेव। यथा इदानीं किं भवत्याः यानमस्ति, तत्र इञ्जिन् नास्ति चेत् यानं चलति वा? न चलति। तथैव केवलम् इञ्जिन् अस्ति चेदपि प्रयोजनं नास्ति, उभयमपि आवश्यकम्। स्थूलं दृश्यते, सूक्ष्मं न दृश्यते, अतः तस्य प्रतिपादनं कृतं, स्थूलस्य प्रतिपादनं न क्रियते। तत् दृष्टं प्रत्यक्षमेव।